शिवाय ॐ श्रीमात्रे नमः ॐ गं गणपतये नमः ॐ श्रीवल्लीदेवसेन सुब्रह्मण्यस्वामिने नमः ॐ अय्यप्पस्वामने नमः श्रीलक्ष्मीनारायणाय नमः ओ महालक्ष्मीये नमः ॐ लक्ष्मीनरसिंहस्वामये नमः ओ कालभैरवस्वामिये नमः ओ, ओ वीरभद्रस्वामिये नमः श्यामलाम्बादेवताय नमः ॐ क्री अच्युतानन्दगोविन्दाय नमः ॐ श्रीराजमातङ्गिये नमः ॐ गादिकौशिकप्रतिपलादा ॐ शरवणभवा सुमन्तो सुमन्तोतवीतार्जुनाय नमः श्रीदत्तशरणं श्रीसायि शरणं ॐ गुरुदक्षिणा ॐ राघवेन्द्रस्वामीये नमः ॐ सच्चदेवाय नमः श्रीरमासहित वीरवेङ्कटसत्यनारायणस्वामी नमः ॐ श्रीसीतारामलक्ष्मणसहित आञ्जनेयस्वामीये नमः ॐ कञ्चिपरमाचार्य ॐ रमणमहर्षिये नमः ॐ सिद्धेश्वरानन्दमहर्षिये नमः काव्यकण्ठगणपतिये नमः अरुणाचलेश्वराय नमः ॐ अरुणाचलेश्वराय नमः महिना ॐ अग्निलिङ्गाय नमः ॐ वायुलिङ्गाय नमः ॐ आकाशलिङ्गाय नमः महिना ॐ जलिङ्गाय न ॐ ऋद्विलिङ्गाय नमः ॐ कामाक्ष्ये नमः ॐ मीनाक्षे नमः ॐ काशीशालाक्षे नमः ॐ काशी अन्नपूर्णे नमः ॐ काशीवारायण कनकदुर्गामाताय नमः सर्वसिद्धगुरुभ्यो नमः अलमेलमङ्गासमेतवेङ्कटेश्वरस्वामी न राधा समेत श्रीकृष्णपरब्रह्मणे शिवाय गं गणपतये नमः ॐ श्रीवल्लीदेवसेन सुब्रह्मण्यस्वामिने नमः ॐ अय्यप्पस्वामीने नमः ॐ श्रीलक्ष्मीनारायणाय नमः ओ, श्री ओ, ओ, श्री ओ महालक्ष्मीये नमः लक्ष्मीनरसिंहस्वामीये नमः ॐ कालभैरवस्वामिये नमः ॐ वीरभद्रस्वामिये नमः ॐ श्यामलाम्बादेवताये नमः अर्च्युतानन्दगोविन्दाय नमः ॐ श्रीराजमातङ्गिये नमः ॐ गादिकौशिकप्रतिपलादा ॐ शरवणभवा ॐ सुमंतो सुमन्तोतु कार्तवीर नमः श्रीदत्तशरणं श्रीसायि शरणं ॐ गुरुदक्षिणामुनक्तये नमः ॐ राघवेन्द्रस्वामीये नमः ॐ सच्चदेवाय नमः श्रीरमासहित वीरवेङ्कटसत्यनारायणस्वामीये नमः ॐ श्रीसीतारामलक्ष्मणसहित आञ्जनेयस्वामीये नमः ॐ कञ्चिपरमाचार्य ॐ रमणमहर्षिये नमः ॐ सिद्धेश्वरानन्दमहर्षिये नमः ॐ काव्यकण्ठगणपतिये नमः अरुणाचलेश्वराय नमयनाय ॐ अरुणाचलेश्वराय नमयना ॐ अग्निलिङ्गाय नमयनाय ॐ वायुलिङ्गाय नमयना ॐ आकाशलिङ्गाय नमः ॐ जललिङ्गाय नमः ॐ द्विलिङ्गाय नमः ॐ कामाक्ष्ये नमः ॐ मीनाक्षे नमः ॐ काशीविशालाक्ष्ये नमः ॐ काशी काशीकन्सपूर्णें काशीवाराहिराताय नमः ॐ कनकदुर्गामाताय नमः सर्वसिद्धगुरुभ्यो नमः अलमेलमङ्गासमेतवेङ्कटेश्वरस्वामीये नम ॐ राधा समेत श्रीकृष्णपरब्रह्मणे